There's been some issue with the Zoom tool, so we have to delay the start. येनाक्षरसमां राजमधिगम्यमहेश्वरात् कृत्स्नङ्गाकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौदागिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानदं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वदरुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः। स्नेहः अस्ति वा? Namaste Acharya, Bhavatah Dvanihi. There's an echo when you speak, so it's difficult to make out. I don't know if it's for others, but Can anyone else confirm if there is an echo from my side? Yes. Just a minute. Am I clearly audible? I hope there's no echo or the voice is clear. Yeah, now it is good. Yes, Echo is there. now it's better, sir. It's better now. 75% better. Okay. We are extremely sorry. Okay. We'll do the Mangalam again. We'll start from this one. Is the screen visible? Yes, Mahodaya. Yes, Mahoday. येनाक्षरसमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। Voice is good, Mahodaya. No problem with the voice now. Thank you, Mahodaya. स्नेहा भगिनी अस्ति वा? Mahoday. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः। नौचङ्युपधाया ह्रस्वः नौचङ्युपधाया ह्रस्वः नौचङ्युपधाया ह्रस्वः नाग्लोऽपि शास्पृदिताम् नाग्लोऽपि च स्फुरिताम् नागोऽपि च स्फुरिताम् भ्राजभासभाषदीपजीवमीनपीडामन्यतरस्याम् भ्राजभासभाषदीपजीवमीलपीडामन्यतरस्याम् भ्राजभासभाषदीपजीवमीलपीडामन्यतरस्याम् लोपः पिबतेरीच्चाभ्यासस्य लोपः पिबतेरीच्चाभ्यासस्य लोपः पिबतेरीच्चाभ्यासस्य तिष्ठतेरित् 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 जिघ्रतेर्वा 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 उरऋत् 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 नित्यं छन्दसि नित्यं छन्दसि नित्यं छन्दसि जयते दिगिलिटि जयतेर्दिगिलिटि जयतेर्दिगिलिटि दयतेर्दिगिलिटि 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 ऋतश्च संयोगादेर्गुणः ऋतश्च संयोगादेर्गुणः ऋतश्च संयोगादेर्गुणः ऋच्छत्रुताम् ऋच्छत्रुतां ऋच्छत्रुतां श्रीदृप्रां ह्रस्वो वा श्रीदृप्रां ह्रस्वो वा श्रीदृप्रां ह्रस्वो वा केणः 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 न कपि न कपि न कपि
आपोन्यतरस्याम् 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 ऋदृशोङि गुणः ऋदृशोङि गुणः ऋदृशोङि गुणः अस्य ते स्थुक् अस्य ते स्थुक् अस्य ते स्थुक् श्वयतेरः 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 पतः पुम् पतः पुं पतः पुं वच उम् वच वच शीङः सार्वधातुके गुणः शीङः सार्वधातुके गुणः शीङः सार्वधातुके गुणः अयङिति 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 उपसर्गाध्रस्स ऊहतेः उपसर्गाध्रस्व ऊहतेः उपसर्गाध्रस्व ऊहतेः एतेर्लिङि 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 अकृत्सार्वधातुकयोर्दीर्घः अकृत् सार्वधातुकयोर्दीर्घः अकृत् सार्वधातुकयोर्दीर्घः च्वौ च च्वौ च च्वौ च रीङृतः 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 रिंशयग्लिङ्क्षु ऋंशयग्लिङ्क्षु ऋंशयग्लिङ्क्षु गुणोत्तिसंयोगाद्योः गुणोर्तिसंयोगाद्योः गुणोर्तिसंयोगाद्योः यङि च यङि च यङि च ईघ्राध्मोः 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 अस्य च्वौ अस्य च्वौ अस्य च्वौ क्यचि च क्यचि च क्यचि च अशनायोदन्यधनाया बुभुक्षा पिपासा गद्धेषु अशनायोदन्यधनाय बुभुक्षा पिपासा गर्धेषु अशनायोदन्यधनाय बुभुक्षा पिपासार्गद्धेषु क्षम्यताम् न छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य न छन्दस्य पुत्रस्य दुरस्युर्द्रविणस्युर्वृषण्यतिरिषण्यति दुरस्युर्द्रविणस्युर्वृषण्यति दुरस्युर्द्रविणस्युर्वृषण्यतिरिषण्यति अश्वाघस्यात् अश्वाधस्यात् अश्वाधस्यात् अश्वाघस्यात् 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 देवसुम्नयोत्यजुषि काठके देवसुम्नयोर्यजुषि काठके देवसुम्नयोर्यजुषि काठके कव्यध्वरपृतनस्यच्चिलोपः कव्यध्वरपृतनस्यर्चिलोपः कव्यध्वरपृतनस्यर्चिलोपः व्यतिस्यतिमास्थामित्तिकिति द्यतिस्यति मास्थामित्तिकिति द्यतिस्यति मास्थामित्तिकिति शाच्छोरन्यतरस्याम् शाच्छोरन्यतरस्यां शाच्छोरन्यतरस्यां धन्यवादाः ध्यानस्ति वा दधातेर्हिः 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 जहातेश्चक्त्वि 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 विभाषाच्छन्दसि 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 सुधितवसुधितनेमधितधिष्वधिषीय च सुधितवसुधितनेमधितधिष्वधिषीय च सुधितवसुधितनेमधितधिष्वधिषीय च दोदद्घोः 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 अच उपसर्गात्तः अच उपसर्गात्तः अच उपसर्गात्तः अपोभि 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 सस्यार्धधातुके तस्यार्धधातुके सस्यार्धधातुके तासस्त्योल्लोपः तासस्त्योर्लोपः
तासस्त्योर्लोपः ऋच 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 ह एति ह एति ह एति यीवर्णयोर्दीधिवेप्योः यीवर्णयोर्दीधिवेव्योः सनिमीमा घुरभलभशकपतपदाम च इस् सनिमीमा घुरभलभ शकपतपदाम च इस् सनिमीमा घुरभलभ शकपतपदाम च इस् आप्न्यप्रिधामीत् आप्न्यप्तिर्धामीत् आप्न्यप्तिर्धामीत् दम्भ इच्च दम्भ इच्च दम्भ इच्च मुचो कर्मकस्य गुणो वा मुचो कर्मकस्य गुणो वा मुचो कर्मकस्य गुणो वा अत्र लोपोऽभ्यासस्य अत्र लोपोऽभ्यासस्य ह्रस्वः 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 फलादिशेषः हलादिशेषः षट्पूर्वाः खयः शर्पूर्वः खयः कुहोश्चुः कुहोश्चुः न कवते यङि न कवतेर्यङि न कवतेर्यङि कृशेश्छन्दसि कृशेश्छन्दसि दाधत्ति दद्धर्ति दद्धर्षिबो भूतु ते तिक्ते लर्ष्यापनीफणत् संसनिष्यदत् करिक्रत्कनिक्रदद्भरिभ्रद्दविध्वतो दविद्युतत्तरित्रतः सरीसृप कंवरी मर्मृज्यानीगन्तीति च दाधर्ति दर्धर्षिबो दाधत्ति पुनः दाधर्ति दर्धर्षिबो भूतु ते भूतु ते तिक्ते लर्ष्यापनीफणत् संसनिष्यदत् करिक्रत्कनिक्रदद्भरिभ्रद्दविध्वतो दविद्युतत् तरीतृपः सरीसृपतं वरीवृजन् मर्मृज्यागनीगन्तीति च दाधर्ति दर्धर्षिबो भूतु ते तिक्ते लर्ष्यापनीफणत् संसनिष्यदत् करिक्रत्कनिक्रदद्भरिभ्रद्दविध्वतो दविद्युतत् तरीत्रतः सरीसृपतं वरीवृजन् मर्मृज्यागनीगन्तीति च अत्र दविद्युतत् तरित्रतस् तरीति दीर्घः नास्ति तरित्रतः सरीसृप पुनः दाधर्ति दर्धर्षिबो भूतु ते तिक्ते लर्ष्यापनीफणत् संसनिष्यदत् करिक्रत्कनिक्रदद्भरिभ्रद्दविध्वतो दविद्युतत् तरित्रतः सरीसृपतं वरीवृजन् मर्मृज्यागनीगन्तीति च अत्र महाप्राणः नास्ति दविद्युतत् नास्ति भवतु उरत् द्युतिस्वाप्योः सम्प्रसारणम् युतिस्वाप्योः सम्प्रसारणम् व्यथोलिटि व्यथोलिटि दीर्घ इणः किति दीर्घ इणः किति अत आदेः तस्मान्नुड्द्विहलः तस्मान्नुड्द्विहलः अश्नोतेश्च भवतेरः ससुवेति निगमे निजान्त्रयाणां गुणश्लौ भृयामित् भृयामित्
अर्तिपिपत्योश्च अर्तिपिपर्त्योश्च बहुलं छन्दसि बहुलं छन्दसि संयतः संयतः ओः पुयञ्ज्यपरे ओः पुयञ्ज्यपरे स्रवति शृणोति द्रवति प्रवति प्लवति च्यवति नां वा स्रवति शृणोति स्रवति शृणोति द्रवति द्रवति प्रवति प्लवति च्यवति नौ वा स्रवति शृणोति द्रवति प्रवति प्लवति च्यवति नौ वा गुणोऽयं लुकोः गुणोऽयं लुकोः दीर्घोकितः दीर्घोकितः नीग्वञ्चुस्रंसु ध्वंसु भ्रंसु कसपतपदस्कन्दाम् नीग्वञ्चुस्रंसु ध्वंसु भ्रंसु कसपतपदस्कन्दा नीग्वञ्चुस्रंसु ध्वंसु भ्रंसु कसपतपदस्कन्दा नुगतोऽनुनासिकान्तस्य नुगतोऽनुनासिकान्तस्य जपजभदहदशभञ्जपशाञ्च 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 चरफलोश्च चरफलोश्च उत्परस्यातः उत्परस्यातः तिच तिच रीगृतुपधस्य च रीगृदुपधस्य च ऋग्रिकौ च लुकि ऋग्रिकौ च लुकि ऋतश्च ऋतश्च सन्वल्लघुनिचं परेण ग्लोपे सन्वल्लघुनिचं परेण ग्लोपे दीर्घो लघोः दीर्घो लघोः अत्स्मृदृत्वरप्रथं रदस्त्रिस्पशाम् अत्स्मृदृत्वरप्रथं रजस्त्रिस्पशाम् अत्स्मृदृत्वरप्रथं रजस्त्रिस्पशाम् विभाषावेष्टिचेष्ट्योः विभाषावेष्टिचेष्ट्योः ईच गणः नौ चङ्षीङश्चाच्छोषत्पूर्वा स्रवति सप्तदश नौ चङिषीङश्चाच्छोषर्पूर्वा स्रवति सप्तदश नौ चङिषीङश्चाच्छोषर्पूर्वा स्रवति सप्तदश इति पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे सप्तमाध्याये चतुर्थः पादः We will revise the third pada. Those have not chanted in the previous week, kindly raise your hand. Is there anyone who has not chanted in the previous week? I think Arun Kumar Madhya, I didn't give a chance last week, I guess. You're on mute, Madhya. Yes, Mahoday. You have memorized the entire pada, right? Yes, Mahoday. Okay. Start. I will ask in between. Okay. देविका सिंशपादित्यवा दीर्घसत्रश्रेयसामात् पुनः देविका सिंशपादित्यवा दीर्घशत्रश्रेयसामात् Slightly the Mahaprana is heard for Dhirga. That is Dirgha. Gha is Mahaprana. Okay. Da is it is heard like the is being told. Devika Simshapa Dityavad Dirghasatra Shreyasamaat Kekaya Mitrayu Pralayana Yade Riyah
नैवाभ्यां पदान्ताभ्यां पूर्वौतताभ्याम् ऐच द्वारादीनां च न्यग्रोधस्य च केवलस्य न कर्म व्यतिहारे स्वागतादीनां च श्वादेरिणि विभाषितमुत्तरम् भस्त्रैषा फर्स्ट लाइन महोदय विभाषितमुत्तरम् जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहनस्य ढे तत्प्रत्ययस्य च नञ शुचीश्वरक्षेत्रज्ञ हेतुभयेषुक् भियो हेतुभयेषुक् स्फायो वः शदेरगतौतः रुहः पोण्यतरस्यां इसु प्रत्ययस्थात् सुक्तान्तात् इषु सुक्तान्तात् कः चजोः घिन्यतोः न्यङ्क्वादीनां च होहन्ते लेटिवा महोदय लेटिवा फर्स्ट लाइन लोपोलेटिवा घेर्लोपोलेटिवा घोर लोपोलेटिवा sorry घोरलोप sorry घोर लोपोलेटिवा ओतशनि सस्याचि लुग्वा दुहदिह लिह गुहाम् आत्मने पदे दन्त्ये क्षमामष्टानाब्धीर्घश्यनि भूसुवोः महोदय भूसुवोः भूसुवोस्तिङ्गि उतो वृद्धिर्लुकिहलि ऊर्णोतेर्विभाषा बहुलं छन्दसि yeah it comes next sutra महोदय बहुलं छन्दसि I'm not getting अस्ति सिचो अस्ति सिचो पृक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः where else have you come across बहुलं छन्दसि? No, Mahodaya, I'm not because I'm doing fourth pada now, so I've not gone back anywhere. So in second pada we saw in 3 places. In 7th Adhyaya, first pada, I guess there are 2 or 3. Because I've not gone back, so I'm doing only fourth and third now. Okay. I need one more week because there are so many sutras, so I have to sit for one more week to go back. Okay, no problem. Okay. Continue. बहुलं छन्दसि रुदश्च पञ्चभ्यः अड्गार्ग्यगालवयोः अध सर्वेषाम् अतो दीर्घो यनि सुपि च बहुवचने झल्येत् ओसि च आङ्गी चापः सम्बुद्धौ च अम्बार्थनद्यो ह्रस्वः औत् अच्छघेः आङ्गोनास्त्रियाम् देविका देवता स्फायो भुजमीनातेर् अतो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः सम्यक् धन्यवादः. So now coming to the Parayana Abhyasa. I don't only Sri Vidya Muthulakshmi Bhagini told last week. Arun Kumar Mahodaya has told today. Anyone else who has memorized? Okay, now coming to Parayana, Janaki Radharam Bhagini. Namaskaram. देविका शिंशपादित्य वाड दीर्घ सत्रक्षेय सामात् केकय मित्रयुप्रलयाणां यादेर्यः नैवाभ्यां पदान्ताभ्यां पूर्वौतौ
महोदय पूर्वौतु पाभ्याम्. No, I'm not able to see that. Just a minute. Got it. Is the screen not visible? No, the screen is visible. The lower hand that is sitting just on that sutra. No issues. Oh, Naivabhyam okay, sorry. पूर्वौ तु ताभ्याम् ऐच् द्वारादीनां च न्यग्रोधस्य च केवलस्य न कर्म व्यतिहारे स्वागतादीनां च श्वधेरिणी श्वादेरिणि. क्षम्यता श्वादेरिणी पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवादृतोः सुसर्वार्धार्जनपदस्य दिशो There, one minute, please. Susarbadhajana. Ja is not Mahaprana, only Dha. Susarbadhajanapadasya. सुसर्वार्धा जनपदस्य सुसर्वार्धा जनपदस्य दिशो मद्राणां प्राच्याङ्ग्रामनगराणां संख्याया संवत्सरसंख्यस्य च वर्षस्या भविष्यति परिमाणान्तस्यां संन्याशानयोः जे प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च नेन्द्रस्य धन्यवादः. सम्यक्. प्रसन्ना भगिनी. नमस्कारः महोदय. नमस्कारः. देवता द्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलथेनुवलजान्तस्य विभाषितमुत्तरम् अर्थात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहनस्य ठे तत्प्रत्ययस्य च नैशुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेण हनस्थो चिन्नलोः अतो हनस्तो नो महाप्राण there. हनस्थो चिन्नलोः अतो युक्चिन् कृतोः नोदात्तोपदेशस्य मान्तस्यानाचमेः जनीवद्योश्च जनिवध्योश्च अतिः व्लीरीक् नूयिक् स्म्यायातां पुङ्नौ शाच्चा साह्वा व्यावेपां युक् वो विथूननेजुक् लीलो नृग्लुका वन्यतरस्यां स्नेहविपातने भियो हेतु भयेषुक् स्पायो वः शदैरगतौ सह. धन्यवादः. सम्यक् उक्तम्. नेक्स्ट संदाल पद्मावती भगिनी. स्पायो वा शदैरगतौ तः स्पायो वः शदैरगतो तः बृहपोऽन्यतरस्यां प्रत्ययस्तात्कात् पूर्वस्यात इदाप्यसुपः न यासयोः उदिचामातः स्थाने यकपूर्वायाः वस्त्रैषा जाज्ञाद्वास्वानान् पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इषुसुक्तात् कः इषुसुक्तान्तात् कः चजोः गिण्यतो हो न्यङ्क्वादीनां च ओ हन्ते निन्नेषुः अभ्यस्ता नो विसर्ग there. हो हन्ते निन्नेषु अभ्यासाच्च एरचने सन्लिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च भुजन् युब्जोपाण्युपतापयोः प्रयाजा.
ಧನ್ಯವಾದ. ಧನ್ಯವಾದः सम्यक्। नेक्स्ट अनुराधा भगिनी। राम राम। राम राम। प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ ओक उचः के ण्य आवश्यके यजयाच रुच प्रवचर्चश्च वचो शब्द संज्ञायां प्रयोज्य नियोज्यौ शक्यार्थे भोज्यं भक्षे घोरलोपो लेटिवा स्क्रीन हाँ ओतः शनि क्यस्याचि लुग्वा दुह दिह लिह गुहामात्मने पदे दन्ते शमामष्टानां दीर्घः शनि ष्टिवु क्लमुचमां शिति क्रमः परस्मैपदेषु इषु गमयमां छः पाघ्राध्मास्थाम्ना दान दृश्यर्ति सर्ति शद सदां पिब जिग्रधमतिष्ठ मन यच्छ पश्यच्छ धौषीय सिदाः सीदाः धौषीय सीदाः धौषीय सीदाः ज्ञाजनोर्जा स्वादीनां रस्वः मीनातेर्निगमे स्क्रीन मीनातेर्निगमे मिदेर्गुणः जुसि च सार्वधातुकार्धधातुकयोः जाग्रो विचिण्णल् नित्सु पुगन्तलघुपदस्य च अत्र my hand is coming नाभ्यस्त्यस्याचिपिति सार्वधातुके भूसुवोस्तिङ्गी उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा गुणोपृक्ते तृणः धन्यवादः भगिनी। Sorry, I धन्यवाद। didn't know this. Okay, धन्यवादः। वेंकटरामन महोदय। वेंकटरामन महोदय। आम् किमपियं ब्रुवयीत् यङ्गो वा सुसभ्यमः पुरुस्तु शम्यमः सार्वधातुके सुसंयमः सार्वधातुके अस्ति शिचो कृत्ये बहुलं छन्दसि रुदश्च पञ्चभ्यः अड् गार्यागालवयोः अड्गार्ग्यगालवयोः अड् नास्ति अड्गार्ग्यगालवयोः अड्गार्ग्यगालवयोः अधः सर्वेषाम् अतो दीर्घो यञ्चि चुपि च अतो दीर्घो यङि चुपि च बहुवचने जल्येत् ओचि च आङ्गी ओसि ओसि ओङ्गी ओसि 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 महोदय ओङ्गी चापः that is angin. That is next sutra. I am talking about the previous sutra. Osi cha. Ongi. ओचि च आङ्गी चापः सम्बुद्धो च अम्बार्थ नद्योर्हस्वः ह्रस्वस्य गुणः जचि स ऋतोङ्गी धन्यवादः महोदय। धन्यवादः। सर्वनाम स्थानयोः धन्यवादः। धन्यवादः। सुजाता भगिनी। नमस्ते महोदय। नमस्कारः। ङेङिति आण्णद्याः याडापः सर्वनाम्नस्याड्रस्वश्च विभाषा द्वितीया तृतीयाभ्यां ङेरां नद्याम्नीभ्यः इदुभ्याम् औत् अच्छगेः आङोनास्त्रियां देविका देवता स्पायो भुज मीनातेरातो दीर्घो विंशतिः
इति Here पाणिनीय bhuja meenate rato dirgho. Meenate rato देविका dirgho. देविका देवता स्पायो बिजमीना ते रतो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। Anyone else would like to chant? Kindly raise your hand. Yeah, I can read, Mahodaya. Ramakrishna Mahodaya. Yes. प्रथमतः Am. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। देविका शिंशपादित्यवार्दीर्घसत्रश्रेयसामातु केकयमित्रयुप्रलयानां या देर्यः नैवाभ्यां पदान्ताभ्यां पूर्वोतुताभ्यामैति द्वारादीनां च निग्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च स्वादेरी पदान्तस्यान्यतरस्याम् उत्तरपदस्य च अवयवादृतोः सुसर्वार्धाज्जनपदस्य दिशो मद्राणां प्राचाङ्ग्रामनगराणाम् संख्यायाः संवत्सरसंख्यस्य च वर्षस्याभविष्यति परिमाणान्तस्या संज्ञाशाणयोः जे प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च नेन्द्रस्य परस्य नमस्कारः। Chitra Modi. नमस्कारः महोदय। देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचान्नगरान्ते जङ्गलधेनुबलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहनस्य ढे तत्प्रत्ययस्य च नञशुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तत यथा पुरयोः पर्यायेण हनस्थोश्चिन्नलोः आतो युक्चिन्कृतोः नोदातोपदेशस्य मान्तस्यानाचमेहे जनिवद्योश्च अर्तिक्रीव्रीरीक्ष्मायातां पुङ्नौ शाच्चासाह्वाव्यावेफां युक् वो विधूनने युक् लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने भियो हेतुभयेषुक् स्पायो वः धन्यवादः। धन्यवादः। Anyone else would like to chant? Kindly raise your hand. Aparajita. हायो वः शदेरगतौतः रुहः पुण्यतरस्यां प्रत्ययस्थात्कात् पूर्वस्यात इदाप्यसुपः न यासयोः उदीचामातस्थाने यकपूर्वायाः भस्त्रैषा जाज्ञाद्वास्वानैः पूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां हस्येकः इसुसुक्तान्तात्कः चजोः कुघिन्यतोः ञङ्क्वादीनां च होहन्तेर्ण्यणिन्येषु अभ्यासाच्च हेरचमि संलिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च भुजन्युब्जौ पाण्यपतापयोः। How many have you memorized, Aparajita?
Mamadev, I'm in the middle of the third pagram. Sri Kriti Narayana, how much have you both released? Until some 60, 70. 60, 70 of third pada. Third pada. Okay. Goda Bhagini. Ram Ram. Ram. Rayajano yajo yajnyange manchergato oka uchahke nyavasyake yajayacha rucha pravacharchascha vacho shabda samjnayam prayojyaniyojau shakyarthe bhojyam bhakshye घोरलोपो लेटिवा ओतश्यनि स्यस्याचि लुक्वा दुहदिह लिह गुहामात्मने पदे दन्त्ये क्षमामष्टानां दीर्घश्यनि स्थिबुक्लमुचमां क्षिति क्रमः परस्मै पदेषु इषु गमीयमां छः पाघ्राध्मास्थाम्नादान् दृश्यर्ति सर्ति शदसदां पिबजिघ्रदमतिष्ठमनयच्छ पश्यर्च्छ धौषीयसीदाः ज्ञाजनोर्जा क्वादीनां ह्रस्वः नीनातेर्निगमे मिदेर्गुणः धन्यवादाः। भरणीश्वरी भगिनी, भरणीश्वरी भगिनी, नमस्ते। नमस्कारः। एकाशी From 81, no? Meena ter nihame. From there. Yes, yes. Meena ter nihame mider gunaha jusicha sarvadhatu karta dhatu kayoho jagro vichinnalingasu जाग्रो विचिन्नल नित्सु जाग्रो विचिन्नल नक्सु निल एक नल नित्सु नल निक्सु जाग्रो विचिन्नल विनल नक्सु एक जाग्रो विचिन्न नल नित्सु जाग्रो विचिन्नल नित्सु जाग्रो चिन्नल निक्सु जाग्रो विचिन्नल जाग्रो विचिन्नल नित्सु निक्सु जाग्रो विचिन्नल नक्सु नल नित्सु नित्सु जाग्रो विचिन्नल निक्सु लघुपदस्य च नाभ्यस्तस्याचि सार्वधातुके भूसुवोस्तिङि भूसुवोस्तिङ् तिङि तिङि scroll. Sorry. उतो बुद्धिर्लुकी उतो बुद्धिर्लुकी हलि वृद्धिर not बुद्धिर वृद्धिर्लुकी हलि तेर्विभाषा गुणो युक्त तृणंग इम ब्रुव ईट तुरुस्तुष्म्यामः सार्वधातुके अस्ति चितो युक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः अड्गार्घ्यघालवयोः अतः सर्वेषाम् अतो दीर्घायङि अतो दीर्घो यङि अतो दीर्घो यङि अस्तु धन्यवादः धन्यवादः। धन्यवादः भगिनी।
Sonia Bagini. नमस्कारः Namaskar. तुपि च बहुवचने छल्येत् ओसि च आङि चापः सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतो निसर्वनामस्थानयोः खेर्निति आङ्नद्याः या डापः सर्वनाम्नस्याद्धरस्वश्च विभाषा द्वितीया तृतीयाभ्यां ङेराम्नद्याम्निभ्यः उदिभ्याम् उदुद्भ्याम् Idudbhyam. इदुद्भ्याम् औत् अच्छखेः आङोङास्त्रियाम् देविका देवता स्फायो भुजमीनते दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः Uttam. Samika. So with this we will close today's class. धन्यवादः सर्वेभ्यः। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। लोकाः समस्ताः सुखिनो भवन्तु। सर्वेभ्यः धन्यवादाः। पुनर्मिलामः। धन्यवाद